मे इदाहमेकं पूर्वं महन्तमानितवनन्तं सर्वसत्त्वमेव विदित्वादि गुरुर्मेतिनन्यः पन्था विद्यतेयाय प्रजापतिश्चलति कल्पे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिवसन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वादो देवेभ्यादपतिज्योतिवनं पुरोहितः पूर्वोददेवेभ्यो जातनुमुरुकाय ब्रह्मये रुचं ब्रह्मण्यमेव देवा अग्रे तदब्रह्मण्यस्वैवं ब्राह्मणो विद्यार्थस्यदेवासंसि श्रीष्ठते लक्ष्मी चक्ण्यामहोरात्रे पार्श्वे नक्षत्राणि रूपं श्रीणौ यातुम्मा ईश्वरन्निखाणा उम्मैखाणा सर्वलोकं मनिखाणा अमृता विदुवस्तुवा सोमृताभिषेकः हनुमानजी यतिनाथ नवरैलो नवरावीने लुचिनापु लुचिने पात्राक्षे महाराज एमना बंदी ओम शुद्धवालः सर्वदत्तवालो मणिवालः आश्विनाः श्रीकाः श्रीताक्षोरुणस्ते गुरुधराय पशुपतये कर्णाजाम